ओम हिरण्यपात्रमदो अपूर्णं भ्रातेन रव्योतामेति एकदा ब्रह्मणं सहरति एकसैव यजमान आयुष्येजो दुधाते साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमे स्थितं राज्यं महाराज्यमाधिपत्यं नैवं समुद्रपर्यायास्यात्सार्वभौमा सार्वायिषा घाता प्रार्था प्रतिदेवरुद्रभुजं काया आये गणानिति यदस्करं बलवन्तं प्रभुत्वं त्वमेव राज्याधिपतिर्भवोवा शङ्केर्मणायास्वरचन्दनानां सुमङ्गल्यं श्रीसदन्ते कामायो अघोरेभ्यो घोरेभ्यो घोरघोरघरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थकारिणे शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते अघोरेभ्यो घोरेभ्यो घोरघोरघरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दीश्वरः प्रचोदयात् श्री गंगा पार्वती सहित नागलिंगेश्वर स्वामिनः नंदीश्वर भृंगेश्वर प्रथमगणदेवताये नमो नमः विशेषतः दिव्यमंगल आनंदकर्पूर नीरांजलिं समर्पयामि नीराजनानन्तरे शुद्धा आचमनीयं समर्पयामि नमस्करोमि।